अगस्त्याष्टकम् अद्य मे सफलं जन्मा चाद्य मे सफलं तपः अद्य मे सफलं ज्ञानं शम्भो त्वत्पाददर्शनात् कृतार्तोऽहं कृतार्तोऽहं कृतार्थोऽहं महेश्वरा अद्य ते पादपद्मस्या दर्शनाद्भक्तवत्सला शिवः शम्भो शिवः शम्भो शिवः शम्भो शिव इति व्याहरतो नित्यं दीनान्यायान्तु यान्तु मे शिवे भक्तिः शिवे भक्तिः शिवे भक्तिर्भवे भवे सदा भूर्यत, सदा भूर्यत्सदा भूर्यत्सुनिश्चल अजन्ममरणं यस्या महादेवान्यदैवतं मा जनिष्यतमद्वंशे जातो वा द्राग्विपद्यताम् जातस्य जायमानस्या गर्भस्तनस्यापि देहिनः मा भून्मम कुले जन्म यस्य शम्भूर्णदैवतं धन्या वयम् धन्या वयम् धन्या, धन्या जगत्त्रये आदिदेवो महादेवो यदस्मत्कुलदैवतं हरशम्भो महादेवा विश्वेशामरवल्लभा शिवशङ्करसर्वात्मनीलकण्ठनमोऽस्तु ते अगस्त्याष्टकमेतत्तु यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते